प्रह्लाद उवाच ब्रह्मादयसुरगणा मुनयोत सिद्धाः सत्वैकतानमतयो वचसां प्रवाहैः नाराधितुं पुरुगुणैरधुनापि पिप्रुः किं तोष्टुमर्हति समे हरिरुग्रजातेः मन्येदनाभिजनरूपतपःश्रुतौजस्तेजः प्रभाव बलपौरुषबुद्धियोगाः नाराधनाय हि भवन्ति परस्य पुंसो भक्त्या तु तोष भगवान् गजयूतपाय विप्राद्विषड्गुणयुताद् अरविन्दनाभपादारविन्द विमुखात् श्वपचं वरिष्ठं मन्ये तदर्पित मनो वचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः नैवात्मनः प्रभुरयं निजलाभपूर्णो मानं जनादविदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानम् तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः तस्मादहं विगत विक्लव ईश्वरस्य सर्वात्मना महि गृणामि यथा मनीषम् नीचोजया गुणविसर्गमनुप्रविष्टः पूयेत येन हि पुमान् अनुवर्णितेन सर्वे ह्यमी विधिकराः तव सत्त्वधाम्नो ब्रह्मादयो वयमिवेश न चोद्विजन्तः क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारैः तद्यच्च मन्युम् असुरश्च हतस्त्वयाद्य मोदेत साधुरपि वृश्चिक सर्पहत्या लोकाश्च निर्वृतिमिताः प्रतियन्ति सर्वे रूपं नृसिंह विभयाय जना स्मरन्ति नाहं बिभेम्यजित तेति भयानकास्य जिह्वार्कनेत्रभ्रुकुटीरवसोग्रतं श्रात् आन्त्रस्रजः क्षतज केसर शङ्कुकर्णात् निर्ह्रादभीत दिगिभात् अरिभिन्नखाग्रात् त्रस्तोऽस्म्यहं कृपणवत्सला दुःसहोग्र संसारचक्रकदनात् ग्रसतां प्रणीतः बद्धः स्वकर्मभिरुषत्तमा तेऽङ्घ्रिमूलम् प्रीतोपवर्गशरणं ह्वयसे कदा नु यस्मात् प्रिया प्रिय वियोग सयोग जन्म शोकाग्निना सकलयोनिषु दह्यमानः दुःखौषधं तदपि दुःखम् अतद्धियाहम् भूमन् भ्रमामि वद मे तव दास्य योगम् सोऽहं प्रियस्य सुहृदः परदेवतायाः लीला कथाः तव नृसिंह विरिञ्च गीताः अञ्जस्तितर्मी अनुगृणन् गुणविप्रमुक्तो दुर्गाणि ते पदयुगालय हंससङ्गः बालस्य नेह शरणं पितरौ नृसिंह नार्तस्य जागदम् उदन्वति मज्जतो नौ तप्तस्य तत्प्रतिविधिर्य इहाञ्जसेष्टः तावद्विभोत्तनुभृताम् त्वदुपेक्षितानाम् यस्मिन् यतो यर्हि येन च यस्य यस्मात्
यस्मै यथा यदुतयस्त्वपरः परो वा भावः करोति विकरोति पृथक् स्वभावः संचोदितः तदखिलं भवतः स्वरूपम् माया मनः सृजति कर्ममयं बलीयः कालेन चोदित गुणानुमतेन पुंसः छन्दोमयं यदजयार्पित षोडशारम् संसार चक्रम् अजकोतितरे त्वदन्यः सत्त्वं हि नित्य विजितात्मगुणः स्वधाम्ना कालो वशीकृत विसृज्य विसर्गशक्तिः चक्रे विसृष्टम् अजयेश्वर षोडशारे निष्पीड्यमानम् उपकर्ष विभो प्रपन्नम् दृष्टा मया दिवि विभो अखिल दिष्ण्यपानाम् आयुश्रियो विभव इच्छति याञ्जनोऽयम् येऽस्मत्पितुः कुपितः स विजृम्भित ब्रूविस्फूर्जितेन लुलिताः स तु ते निरस्तः तस्मादमूस्तनुभृताम् अहमाशिषोऽज्ञ आयुश्रियम् विभवम् ऐन्द्रियमाविरिञ्चात् नेच्छामि ते विलुलितानुरुविक्रमेण कालात्मनोपनय माम् निजभृत्यपार्श्वम् कुत्राशिषः श्रुतिसुखाः मृगतृष्णिरूपाः क्वेदम् कलेवरम् अशेषरुजाम् विरोहः निर्विद्यते न तु जनो यदपीति विद्वान् कामाननम् मधुलवैः शमयन् दुरापैः क्वाहम् रजः प्रभव ईशतमोऽधिकेऽस्मिन् जातः सुरेतरकुले क्वतवानुकम्पा न ब्रह्मणो न तु भवस्य न वैरमायाः यन्नेऽर्पितः शिरसि पद्मकरः प्रसादः नैषा परावरमतिः भवतो ननु स्यात् जन्तोर्यतात्मसुहृदो जगतस्तथापि संसेवया सुरतरोरिव ते प्रसादः सेवानुरूपमुदयो न परावरत्वम् एवम् जनम् निपतितम् प्रभवाहि कूपे कामाभिकामम् अनुयः प्रपतन् प्रसङ्गात् कृत्वात्मसात् सुरर्षिणा भगवन् गृहीतः सोऽहम् कथम् नु विसृजे तव भृत्यसेवाम् मत्प्राणरक्षणम् अनन्ता पितुर्वधश्च मन्ये स्वभृत्य ऋषिवाक्यम् ऋतम् विधातुम् खड्गम् प्रगृह्य यदवोचद् असद्विदित्सुः त्वामीश्वरो मदपरोवतु कं हरामि एकस्त्वमेव जगदेतदमुष्ययत्वम् नाद्यन्तयोः पृथगवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरम् निजमाययेदम् नानेव तैरवसितस्तदनुप्रविष्टः त्वम् वा इदम् सदसदीश भवांस्ततोऽन्यो माया यदात्मपरबुद्धिरियम् ह्यपार्ता यद्यस्य जन्म निधनम् स्थितिरीक्षणम् च तद्वै तदेव वसुकालवदष्टितर्वोः न्यस्येदमात्मनि जगद्विलयाम्बुमध्ये शेषे आत्मना निजसुखानुभवो निरीहः योगेन मीलितदृग् आत्मनिपीतनिद्रः तुर्ये स्थितो न तु तमो न गुणांश्च युङ्क्षे तस्यैव ते वपुरिदम् निजकालशक्त्या सञ्चोदित प्रकृतिधर्मण आत्मगूढम्
अम्भस्यनन्तशयनात् विरमत्समादेहे नाभेरभूत् स्वकणिकावटवन्महाब्जम् तत्सम्भवः कविरतोऽन्यदपश्यमानः त्वां बीजमात्मनि ततम् स्वबहिर्विचिन्त्य नाविन्दत् अब्दशतम् अप्सु निमज्जमानो जातेऽङ्कुरे कथमुहोपलभेत बीजम् सत्त्वात्मयोनिः अतिविस्मितास्थितोऽब्जम् कालेन तीव्रतपसा परिशुद्धभवः त्वाम् आत्मनीश भुवि गन्धमिवाति सूक्ष्मम् भूतेन्द्रियाशयमये विततम् ददर्श एवम् सहस्रवदनाङ्घ्रिशिरः करोरु नासास्य कर्ण नयनाभरणायुधाढ्यम् मायामयम् सदुपलक्षित सन्निवेशम् दृष्ट्वा महापुरुषम् आपमुदम् विरिञ्चः तस्मै भवान् हयशिरस्तनुवम् च बिभ्रत् वेदद्रुहौ अतिबलौ मधुकैटभाक्यौ हत्वा नयत् श्रुतिगणांस्तु रजस्तमश्च सत्त्वम् तव प्रियतमाम् तनुमामनन्ति इत्थम् ऋतिर्यगृषिदेवजशावतारैः लोकान् विभावयसि हंसि जगत्प्रतीपान् धर्मम् महापुरुषापासि युगानुवृत्तम् छन्नः कलौ यदववस्त्रियुगोत सत्त्वम् नैतन्मनस्तव कथासु विकुण्ठनाथ सम्प्रीयते दुरितदुष्टम् असाधु तीव्रम् कामातुरम् हर्षशोकभयैषणार्थम् तस्मिन् कथम् तव गतिम् विमृशामि दीनः जिह्वैकतोच्युत विकर्षति मा वितृप्ता शिष्णोऽन्यतः त्वगुदरम् श्रवणम् कुतश्चित् घ्राणोऽन्यतः चपलदृक् क्वच कर्मशक्तिः बह्व्यः सपत्न्यैव गेहपतिम् लुनन्ति एवम् स्वकर्मपतितम् भववैतरण्याम् अन्योन्यजन्ममरणाशन भीतभीतम् पश्यन् जनम् स्वपरविग्रहवैरमैत्रम् हन्तेति पारचरपिपृहि मूढमद्य कोऽन्वत्र ते अखिलगुरो भगवन्प्रयास उत्तारणेऽस्य भवसम्भवलोपहेतोः मूढेषु वै महदनुग्रह आर्तबन्धो किं तेन ते प्रियजनान् अनुसेवताम् नः नैवोद्विजे परदुरत्यय वैतरण्याः त्वद्वीर्यगायन महामृतमग्नचित्तः शोचेततो विमुखचेतस इन्द्रियार्थमायासुखाय भरमुद्वहतो विमूढान् प्रायेण देवमुनयः स्वविमुक्तिकामाः मौनम् चरन्ति विजने न परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्षये को नान्यम् त्वदस्य शरणम् भ्रमतोऽनुपश्ये यन्मैथुनादिगृहमेधि सुखम् हि तुच्छम् कण्डूयनेन करयोरिव दुःखदुःखम् तृप्यन्ति नेह कृपणा बहुदुःखभाजः कण्डूतिवन्मनसिजम् विषहेत धीरः
मौनव्रत श्रुत तपो अध्ययन स्वधर्म व्याख्यारहो जप समाधय आपवर्ग्याः प्रायः परं पुरुषते त्वजितेन्द्रियाणां वार्ता भवन्त्युत नवात्र तु दाम्बिकानां रूपे इमे सदसति तव वेदसृष्टे बीजाङ्कुराविव न चान्यद् अरूपकस्य युक्ताः समक्षमुभयत्र विचिन्वते त्वाम् योगेन वह्निमिव दारुषु नान्यतस्यात् त्वं वायुरग्निरवनिः वियदम्बुमात्राः प्राणेन्द्रियाणि हृदयं चिदनुग्रहश्च सर्वं त्वमेव सगुणो विगुणश्च भूमन् नान्यत्वदस्त्यपि मनोवचसा निरुक्तम् नैते गुणानगुणिनो महदादयो ये सर्वे मनः प्रभृतयः सह देवमर्त्याः आद्यन्तवन्त उरुगाय विदन्ति हि त्वाम् एवं विमृश्य सुधियो विरमन्ति शब्दात् तत्ते अर्हत्तमा नमस्तुति कर्म पूजाः कर्म स्मृतिश्चरणयोः श्रवणं कथायां संसेवयां त्वयि विनेति षडङ्गया किं भक्तिं जनः परमहंसगतौ लभेत।